ॐ नमो भगवते वासुदेवाय। अथ सप्तमोऽध्यायः। ब्रह्मोवाच यत्रोद्यतः क्षितितलोद्धरणाय बिभ्रत् क्रोडीं तनुं सकलयज्ञमयीमनन्तः अन्तर्महार्णव उपागतमादिदैत्यं तं दंष्ट्रयाद्रिमिव वज्रधरो ददार जातो रुचेरजनयत् सुयमान् सुयज्ञ आकूतिसूनुरमरानथ दक्षिणायां लोकत्रयस्य महती महरद् यदार्तिं स्वायम्भुवेन मनुना हरिरित्यनूक्तः जज्ञे च कर्दमगृहे द्विजदेवहूत्यां स्त्रीभिः समं नवभिरात्मगतिं स्वमात्रे ऊचेयात्मसमलङ्घुनसङ्गपङ्कमस्मिन् विधूय कपिलस्य गतिं प्रपेदे अत्रेरपत्यमभिकाङ्क्षत आह तुष्टो दत्तो मयाहमिति यद्भगवान् स दत्तः यत्पादपङ्कजपरागपवित्रदेहा योगर्धिमा पुरुभयीं यदुहैहयाद्याः तप्तं तपो विविधलोकसृशिक्षया मे आदौ सनात् स्वतपसः स चतुःसनोऽभूत् प्राक्कल्पसम्प्लवविनष्टमिहात्मतत्त्वं सम्यग् जगादमुनयो यदचक्षतात्मन् धर्मस्य दक्षदुहितर्यजनिष्ठमूर्त्यां नारायणो नर इति स्वतपः प्रभावः दृष्ट्वात्मनो भगवतो नियमावलोपं देव्यस्त्वनङ्गपृतना घटितुं न सेकुः कामं दहन्ति कृतिनो ननु रोषदृष्ट्या रोषं दहन्तमुत तेन दहन्त्यसह्यं सोऽयं यदन्तरमलं प्रविशन् बिभेति कामः कथं नु पुनरस्य मनः श्रयेत विद्धः सपत्न्युदितपत्रिभिरन्तिराज्ञो बालोऽपि सन्नुपगतस्तपसेवनानि तस्मा अदाध्रुवगतिं गृणते प्रसन्नो दिव्याः स्तुवन्ति मुनयो यदुपर्यधस्तात् यद्वेनमुत्पथगतं द्विजवाक्यवज्र विप्लुष्टपौरुषभगं निरये पतन्तं त्रात्वार्थितो जगति पुत्रपदं च लेभे दुग्धावशूनि वसुधा सकलानि येन नाभेरसा वृषभ आससुदेविशूनुर्यो वै चचार समदृग्जडयोगचर्याम् यत्पारमहंस्यमृषयः पदमामनन्ति स्वस्थः प्रशान्तकर्णः परिमुक्तसङ्गः सत्रे ममास भगवान् हयसीरसाथो साक्षात् स यज्ञपुरुषस्तपनीयवर्णः छन्दोमयो मखमयोऽखिलदेवतात्मा वाचो बभूवुरुसति स्वसतोऽस्य नस्तः मत्स्यो युगान्तसमये मनुनोपलब्धः क्षोणीमयो निखिलजीवनिकायकेतः विस्रंसितानुरुभये सलिले मुखान्मे आदाय तत्र विजहार हवेदमार्गान् क्षीरो दधावमरदानवयूथपाना मुन्मथ्नताममृतलब्धय आदिदेवः पृष्ठेन कच्छपवपुर्विदधार गोत्रं निद्राक्षणोऽद्रिपरिवर्तकसानकण्डूः त्रैविष्टपोरुभयः कृत्वा भ्रमद्भ्रुकुटिदंष्टकरालवक्त्रं दैत्येन्द्रमासु गदयाभिपतन्तमारा दूरौ निपात्य विददार नखैः स्फुरन्तम् अन्तः सरस्युरुबलेन पदे गृहीतो ग्राहेण यूथपतिरम्बुजहस्त आर्तः आहेदमादिपुरुषाखिललोकनाथ तीर्थस्रवः श्रवणमङ्गलनामधेय श्रुत्वा हरिस्तमरनार्थिनमप्रमेयस्
चक्रायुधः पतगराजभुजाधिरूढः चक्रेण नक्रवदनं विनिपाट्य तस्माद्धस्ते प्रगीय भगवान् कृपयोज्जहार ज्यायान् गुणैरवरजोऽप्यतितेः सुतानां लोकान् विचक्रम इमान् यदथाधियज्ञः क्ष्मां वामनेन जगृहे त्रिपदच्छलेन याच्यामृते पथि चरन् प्रभुभिर्न चाल्यः नार्थो बलेरयमुरुक्रमपादसौ च मापः शिखाधृतवतो विबुधाधिपत्यम् यो वै प्रतिश्रुतमृतेन चिकीर्षदन्य दात्मानमङ्गशिरसा हरये भीमेने तोभ्यं च नारदभृशं भगवान् विवृद्ध भावेन साधु परितुष्ट उवाच योगम् ज्ञानं च भागवतमात्मसतत्त्वदीपं यद्वासुदेव शरणाविदुरञ्जसैव चक्रं च दिक्ष्वविहतं दशसु स्वतेजो मन्वन्तरेषु मनुवंशधरो बिभर्ति दुष्टेषु राजसु दमं व्यदधात् स्वकीर्ति सत्ये त्रिपिष्ठ उसतीं प्रथयंश्चरित्रैः धन्वन्तरिश्च भगवान् स्वयमेव कीर्तिर्नाम्ना नृणां पुरुरुजां रुज आशुहन्ति यज्ञे च भागममृतायुरवावरुन्ध आयुश्च वेदमनुशास्त्यवतीर्य लोके छत्रं क्षयाय विधिनोपभृतं महात्मा ब्रह्मधृगुज्झितपथं नरकार्तिलिप्सो उद्धन्त्यसाववनिकण्टकमुग्रवीर्यस्त्रिः सप्त कृत्वा उरुधार परश्वधेन अस्मत्प्रसादसुमुखः कलया कलेश इक्ष्वाकुवंश अवतीर्य गुरोर्निदेशे तिष्ठन् वनं सदयितानुज आविवेश यस्मिन् विरुध्य दशकन्धर आर्तिमार्च्छत् यस्मादादुदधिरूढभयाङ्गवेपो मार्गं सपद्य रिपुरं हरवद्दिधक्षोः दूरे सुहृन्मथितरोषसुसोणदृष्ट्या तातप्यमानमकरोरगनक्रचक्रः वक्षस्थलस्पर्शरुग्णमहेन्द्रवाह दन्तैर्विडम्बितककुब्जुष ऊढहासं सद्योषुभिः सह विनेष्यति दारहर्तुर्विस्फूर्जितैर्धनुष उच्चरतोऽधिसैन्ये भूमेः सुरेतरवरूथ विमर्दितायाः क्लेशव्ययाय कलयास्थितकृष्णकेशः जातः करिष्यति जनानुपलक्ष्य मार्गः कर्माणि चात्ममहिमोपनिबन्धनानि तोकेन जीवहरणं यदुलूकिकायास्त्रैमासिकस्य च पदा सकटोपवृत्तः यद्रिङ्गतान्तर्गतेन दिविस्पृशोर्वा उन्मूलनं त्वितरथार्जुनयोर्न भाव्यम् यद्वै व्रजे व्रजपशून्विशतोऽयपीथान् पालांस्त्वजीवयदनुग्रहदृष्टिवृष्ट्या तच्छुद्धयेति विषवीर्यविलोलजिह्व मुच्चाटयिष्यदुरगं विहरन् हृदिन्यां तत्कर्म दिव्यमिव यन्निशि निःशयानं दावाग्निना शुचिवने परिदह्यमाने उन्नेष्यति व्रजमतो वशितान्तकालं नेत्रेऽपि धाय सबलो नधिगम्य वीर्यः गृहणीत यदुपबन्धममुष्य माता शुल्बं सुतस्य न तु तत्तदमुष्यमाति यज्जृम्भतोऽस्य वदने भुवनानि गोपी संवीक्ष्य शङ्कितमनः प्रतिबोधितासीत् नन्दं च मोक्ष्यति भयाद्वरुणस्य पाशाद् गोपान् बिलेषु पिहितान्मयसूनुना च अह्न्यामृतं निशिशयानमतिश्रमेण लोकं विकुण्ठमुपनेष्यति गोकुलं स्म गोपैर्मखे प्रतिहते व्रजविप्लवाय देवेऽभिवर्षति पशून् कृपया रिरक्षुः धर्तोच्छिलीन्द्रमिव सप्त दिनानि सप्त
वरसो महीध्रमनघैककरे सलीलम् क्रीडन् वने निशि निशाकररश्मिगौर्यां रासोन्मुखः कल्पदायतमूर्च्छितेन उद्दीपितस्मररुजां व्रजभृद्वधूनां हर्तुर्हरिष्यति शिरोधनदानुगस्य ये च प्रलम्बखरदर्दुरकेस्यरिष्ट मल्लेभकंसयवनाः कुजपौण्ड्रकाद्याः अन्ये च साल्वक पिबल्वलदन्तवक्त्र सप्तोक्षसम्बरविदूरथरुक्मिमुख्याः ये वा मृधे समिति शालिन आत्तचापाः काम्बोजमत्स्यकुरुकैकयसृञ्जयाद्याः यास्यन्त्यदर्शनमलं बलपार्थ भीमा व्याजाह्वयेन हरिणा निलयं तदीयम् कालेन मीलितधियामवमृश्य नृणां स्तोकायुषां स्वनिगमो बत दूरपारः आविर्हितस्त्वनुयुगं सहि सत्यवत्यां वेदद्रुमं विटपसो विभजिष्यति स्म देवद्विषां निगमवर्त्मनि निष्ठितानां पूर्भिर्मयेन विहिताभिरदृश्यतुर्भिः लोकान्घ्नतां मतिविमोहमतिप्रलोभं वेसंविधाय बहुभाष्यत औपधर्म्यम् यर्ह्यालयेष्वपि सतां न हरिः कथास्युः पाखण्डिनो द्विजजना वृषला नृदेवाः स्वाहा स्वधा वसडिति स्म गिरो न यत्र शास्ता भविष्यति कलेर्भगवान् युगान्ते सर्गे तपोहमृषयो नव ये प्रजेशाः स्थाने च धर्ममखमन्वमरावनीशाः अन्ते त्वधर्महरमन्युवसासुराद्या मायाविभूतय इमाः पुरुषक्तिभाजः विष्णोर्नुवीर्यगणनां कतमोर्हतीह यः पार्थिवान्यपि कविर्विममे रजांसि च स्कम्भयः स्वरं हसास्खलतात्रिपिष्ठं यस्मात्त्रिसाम्य सदनादुरुकम्पयानम् नान्तं विदाम्यहममी मुनयोऽग्रजास्ते मायाबलस्य पुरुषस्य कुतो परे ये गायन् गुणान् दशशतानन आदिदेवः शेषोऽधुनापि समवस्यति नास्य पारम् येषां स एव भगवान् दययेदनन्तः सर्वात्मनाश्रितपदो यदि निर्व्यलीकम् ते दुस्तरामतितरन्ति च देवमायां नैषां ममाहमिति धीः स्वशृगालभक्ष्ये वेदाहमङ्गपरमस्य हि योगमायां योऽयं भवश्च भगवानथ दैत्यवर्यः पत्नीमनुः स च मनुश्च तदात्मजाश्च प्राचीनबर्हिर्रिभुरङ्ग उत ध्रुवश्च इक्ष्वाकुरैलमुचुकुन्दविदेहगाधि रघ्वम्बरीशसगरागयनाहुषाद्याः मान्धात्रलर्कशतधन्वनुरन्ति देवा देवव्रतो बलिर्मूर्तरयोद्दिलीपः सौभर्युतङ्कशिबिदेवलपिप्पलाद सारस्वतोद्धवपराशरभूरिशेनाः येऽन्ये विभीषण हनूमदुपेन्द्रदत्त पार्थार्ष्टिसेन विदुरश्रुतदेववर्याः ते वै विदन्त्यतितरन्ति च देवमायां स्त्रीशूद्रहूनशबरा अपि पापजीवाः यद्यद्भुतक्रमपरायणशीलशिक्षा स्त्रियग्जना अपि किमु श्रुतधारणा ये शश्वत्प्रशान्तमभयं प्रतिबोधमात्रं शुद्धं समं सदसतः परमात्मतत्त्वं शब्दो न यत्र पुरुकारकवान् क्रियार्थो मायापरैत्यभिमुखे च विलज्जमाना तद्वै पदं भगवतः परमस्य पुंसो ब्रह्मेति यद्विदुरजस्रसुखं विशोकम् सध्र्यङ्गनियम्य यतयो यमकर्तहेतिं जह्युः स्वराडिव निपानखनित्रमिन्द्रः
सश्रेयसामपि विभुर्भगवान् यतोऽस्य भावस्वभावविहितस्य सतः प्रसिद्धिः देहे स्वधातुविगमेनु विशीर्यमाणे व्योमेव तत्र पुरुषो न विशीर्यतेजः सोऽयं ते विहितस्तात भगवान् विश्वभावनः समासेन हरेर्नान्य दन्यस्मात् सदसच्चयत् इदं भागवतं नाम यन्मे भगवतोदितं संग्रहोऽयं विभूतीनां त्वमेतद्विपुलीकुरु यथा हरौ भगवति नृणां भक्तिर्भविष्यति सर्वात्मन्यखिलाधारे इति संकल्प्य वर्णय मायां वर्णयतो मुष्य ईश्वरस्यानुमोदतः शृण्वतः श्रद्धया नित्यं माययात्मानमुह्यति। ओम जय जय श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां द्वितीयस्कन्धे ब्रह्मनारद संवादे सप्तमोत्सवः। श्रीकृष्णार्पणमस्तु।